श्री उमा स्तोत्र उमा कात्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी रुद्राणी शर्वाणी सर्वमङ्गला अपर्णा पार्वती दुर्गामृडाणि चण्डिकाम्बिका आर्या दाक्षायणी चैव गिरिजा कात्मजा स्कन्दमाता दयाशीला भक्तरक्षा च सुन्दरी भक्तवश्या चलावण्या निधिः सर्वसुखप्रदा सुखप्रदा महादेवी भक्तमनोह्लादिनी कठिनस्तनी कमलाक्षी दयासारा कामाक्षी नित्ययौवना सर्वसम्पत्प्रदा कान्ता सर्वसम्मोहिनीमही शुभप्रिया कम्बुकण्ठी कल्याणी कमलप्रिया सर्वेश्वरी च कलशहस्ता विष्णुसहोदरी वीणावादप्रिया सर्वदेवसम्पूजिताङ्घ्रिका कदम्बारण्यनिलया विन्ध्याचलनिवासिनी हरप्रिया कामकोटिपीठस्था वाञ्छितार्थदा श्यामङ्गा चन्द्रवदना सर्ववेदस्वरूपिणी सर्वशास्त्रस्वरूपा च सर्वदेशमयी तथा पुरुः देवी सर्ववेद्या गुणप्रिया पुण्यस्वरूपिणी वेद्या पुरुः तत्स्वरूपिणी पुण्योदया निराधारा शुनासीराभिपूजिता नित्यपूर्णा मनोगम्या निर्मलानन्दपूरिता वागीश्वरी नीतिमती मञ्जुला मङ्गलप्रदा वाग्मिणी मञ्जुला वन्द्या वयोवस्थाविवर्जिता वाचस्पतिर्महालक्ष्मीर्महामङ्गलनायिका सिंहासनमयी सृष्टिस्थितिसंहारकारिणी महायज्ञानेत्ररूपा सावित्री ज्ञानरूपिणी वररूपधरा योगा मनोवाचामगोचरा दयारूपाचका लग्ना शिवधर्मपरायणा वज्रशक्तिधरा चैव सूक्ष्माङ्गी प्राणधारिणी हिमशैलकुमारी च शरणागतरक्षिणी सर्वागमस्वरूपा च दक्षिणाशङ्करप्रिया दयाधारा महानागधारिणी त्रिपुरभैरवी नवीनचन्द्रमश्चूडप्रिया त्रिपुरसुन्दरी इति श्री उमाष्टोत्तरशतनामस्तोत्रम्